श्रीगणेशाय नमः। अथ श्रीदेवी ब्रह्मचारिणी स्तोत्रम्। ध्यानम्। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु ब्रह्मचारिणी। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजं बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नत महापीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धुकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां
चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकरसच्छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तिष्ठदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमां अकारां मरालोद्वहां मायां माधवसोदरीं मरकतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् अथ श्री देवी चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टी प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टी प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टी प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशिकमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं
विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। श्री ब्रह्मचारिणी चंद्रघंटा देव्यार्पणमस्तु। अथ श्री देवी ब्रह्मचारिणी स्तोत्रम्। ध्यानम्। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु ब्रह्मचारिणी। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजं बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओंकाराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नत महापीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धुकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासन संस्थितां हयमुख अगस्त्यादिपूज्यां हठात्
कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हा हा हू हू मुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकरसच्छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तिष्ठदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमां अकारां मरालोद्वहां मायां माधवसोदरीं मरकतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् अथ श्री देवी चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं
नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। श्री ब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु। अथ श्री देवी ब्रह्मचारिणी स्तोत्रम्। ध्यानम्। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजं बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओंकाराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नत महापीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत्
शूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धुकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हा हा हू हू मुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदुःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकरशच्छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायां माधवसोदरीं मर्कतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् अथ श्री देवी चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां
कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टी प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टी प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टी प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। श्री ब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु।